ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षट्पञ्चाशत्तमं दशकं। कालीयमर्दने भगवदनुग्रहवर्णनम्। रुचिरकम्पितकुण्डलमण्डल सुचिरमीशननर्थितपन्नगे अमरताडितदुन्दुभिः सुन्दरं वियति गायति दैवतयौवते। नमति यद्यतमुष्य शिरोहरे परिविहाय तदुन्नतमुन्नतम् परिमथन् पदपङ्करुहाचिरं व्यहरथाः करतालमनोहरम् त्वदभग्नविभुग्नफनागणे कलितशोणितशोणितपाथसि फणिपताववसीदति सन्नताः तदबलास्तव माधव पादयोः। अयि पुरैव चिराय परिश्रुत त्वदनुभावविलीनहृदोहिताः मुनिभिरप्यनवाप्य पथैस्तवैः नुनुवुरीश भवन्तमयन्त्रितम्। फणिवधूजनभक्तिविलोकन प्रविकसत्करुणाकुलचेतसा फणिपतेर्भवताच्युतजीवितः त्वयि समर्पितमूर्तिरवानमत्। रमणकौव्रजवारिधिमध्यगं फणिरिपूर्णकरोति विरोधिताम् इति भवद्वचनान्यतिमानयन् फणिपतिर्निरगादुरगैः समं फणिवधूजनधत्तमणिव्रजज्वलितहार तुकूलविभूषितः तटगतैः प्रमदाश्रुविमिश्रितैः समगतः स्वजनैर्दिवसावधौ निशिपुनस्तमसा व्रजमन्दिरं व्रजितुमक्षमयेव जनोत्करे स्वपति तत्र भवच्चरणाश्रये दवकृशानुररुन्धसमन्ततः प्रभुदितानथ पालय पालयेत् युदयतार्तरवान् पशुपालकान् अवितुमाशु पफात महानलं किमिह चित्रमयं खलु ते मुखम् शिखिनिवर्णत एव हि पीतता परिलसत्यधुना क्रिययाप्यसौ इति नुतः पशुपैर्मुदितैर्विभो हर हरे दुरितैः सह मे गदान्। इति श्रीमन्नारायणीये कालीयमर्दने भगवदनुग्रहवर्णनं नाम षट्पञ्चाशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा।